व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य द्वितीयपादस्य तदस्यास्तस्मिन्निति मतु इति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। अधुना विचारः भवति यत् एतद्विषये अस्ति इति प्रयोगः यः वर्तते तदस्यास्ति अस्ति इति प्रयोगस्य सूत्रे किं प्रयोजनं वर्तते इति विषये विचारः प्रचलति। तस्मिन्नेव विचारक्रमे भाष्यकारः पूर्वं यद् अस्ति इति पदस्य प्रयोजनं कथितवान् तत्रैव पुनः अत्र विचारयति इदं तर्हि प्रयोजनम् अस्ति युक्तात् यथा स्यात् अनन्तरादि युक्तान् मा भूतिति। अर्थात गावः सन्ति अस्य अत्र तु भवेत् मतु प्रत्ययः, किन्तु गावः अनन्तरः यस्य गावः समीपे यस्य गावः अन्तिके अस्य इति विग्रहे मतु प्रत्ययः न भवेत्, केवलम् अस्ति इत्यस्यैव योगे भवेत्। एतदर्थम् अत्र अस्ति इति ग्रहणं वर्तते इति प्रयोजनं भाष्यकारः आह। इदं तर्हि प्रयोजनम् अस्ति युक्तात् यथा स्यात् अनन्तरादि युक्तात् मा भूत् इति। गावः अस्य अनन्तराः गावः अस्य समीपे एवं रूपेण अत्र प्रसंगः उपस्थापितः भगवता भाष्यकारेण। अतः अत्र अस्ति इत्यस्य योगे तु भवति, किन्तु अनन्तरा शब्दस्य प्रयोगः भवति चेत् समीप शब्दस्य अन्तिक शब्दस्य चेत् प्रयोगः भवति तर्हि न भवति। अत्र पुनः एतद्विषये जिज्ञासा भवति। अथ क्रियमाणेऽपि अस्ति ग्रहणे इह कस्मान्न भवति गावः अस्य सन्ति अनन्तराः। अर्थात अस्ति इति प्रयोगोऽपि भवतु, अनन्तराः इति प्रयोगो भवति, समीपे वा इति प्रयोगो भवतु, तर्हि अत्र भवितुमर्हति वा मतु प्रत्ययः न वा भवितुमर्हति इति प्रश्नः भवति। अथ क्रियमाणेऽपि अस्ति ग्रहणे इह कस्मान्न भवति गावः अस्य सन्ति अनन्तराः गावः अस्य सन्ति समीपे अन्तिके वा। एतद्विषये कैयटः अपि किञ्चित् वक्ति। सः कथयति केवलानाम् अनन्तरादीनां भवतु अस्ति ग्रहणात् निरासः, इह तु सत्ता सद्भावात् प्राप्नत्येव प्रत्ययः। अर्थात केवलम् अनन्तरादीनां प्रयोगे भवतु नाम मतु प्रत्ययः न स्यात्, किन्तु तदर्थम् अत्र अस्तिग्रहणं चरितार्थं भवति। किन्तु यदा अस्तिग्रहणमपि भवति अनन्तरादिग्रहणमपि भवति तदा तु प्रत्ययः भवितव्यं, यतोहि अस्ति इत्यस्य प्रयोगस्तु अस्त्येव। भाष्यकारः एतस्य समाधानं वदति।
क्षमतां तत्र एकः अपरूपी विचारः नागेषु विहितः उद्यते वर्तते। सोऽपि शोभनः विचारः अस्माभिः सोऽपि विचारः ज्ञातव्यो वर्तते। अत्र एतद्विषये यः अत्र एकः शब्दः वर्तते प्रकृत्यर्थोपाधिः इति। अत्र प्रकृत्यर्थोपाधित्वेन अस्ति इत्यस्य अनन्तर इत्यस्य समीप इत्यस्य प्रयोगः भवति। तर्हि तत्र प्रकृत्यर्थोपाधि इति विषये अत्र किञ्चित् कथनं वर्तते नागेशस्य। नागेशः पूर्वं शङ्कते ननु तस्य षष्ठ्यर्थत्वात् प्रत्ययार्थं वक्तुं युक्तं न तु प्रत्ययार्थोपाधित्वम् इति चेत्, अर्थात् अनन्तरः समीपे एते षष्ठ्याः अर्थाः भवन्तु, प्रकृत्यर्थोपाधि कथनस्य का आवश्यकता वर्तते इति प्रश्नः आयाति। तत्र विषये तत्खण्डनं नागेशः कथयति आनन्तर्यादीनाम् अनन्तरादिपदप्रयोगाभावे षष्ठ्यर्थत्वाभावात्, अर्थात् यावत् आनन्तर्यादीनां शब्दानां प्रयोगः न भवति तावत् षष्ठ्यर्थत्वेन तेषाम् अर्थानां प्रतीतिः न भवितुमर्हति इति तात्पर्यं वर्तते। न हि अनन्तरादि प्रयोग मंत्र ब्राह्मणस्य कमला इत्यादौ सत्य प्रकरणादौ आनन्तर्य प्रतीतिरस्ति। अस्तेरनन्तरे समीपे व इत्यादि भाष्यम् अनन्तरादि पदाध्याहारेण तन्निरूपित संबंधार्थिका षष्ठी इति एव विचार परम वर्तते। अतएव असामर्थ्यात् अत्र वृत्तिर्न भवति इति भाष्यकारः अग्रे तत्र कथयति। यत्र तु प्रकरणादिना वाक्यैकदेश न्यायेन आनन्तर्यादि प्रतीतिः भवति तत्रापि गावः इति सुबुत्पत्तिर्गो शब्दात् स्वार्थ परादेव इति न समर्थ प्रकृता सुबन्तस्य संबंधः इति तत्र मतु प्रत्ययः न भवति। इत्येवं कर्मणि च इति सूत्रे भाष्ये अयं विषयः उपस्थापितः इति नागेशः वदति। भाष्यकारः कथयति यत् गावः सन्ति अनन्तरः अस्य, गावः सन्ति समीपे अस्य इत्यादि विग्रहे अत्र मतु प्रत्ययः न भवितुमर्हति। यतो हि समर्था पदविधिः इत्यस्य सम्बन्धः सम्पूर्णेषु पदविधिषु वर्तते। अत्र पदविधित्वेन अत्र पंचानाम वृत्तीनां ग्रहणं भवति। कृत् तद्धि समासैः सनाद्यन् धातुरूपाः पंचवृत्तयः, तेन तद्धि वृत्तेरपि ग्रहणं भवति। फलतः समर्थैव प्रत्ययविधानम् इति कृत्वा अत्र असामर्थ्यात् प्रत्ययविधानं न भवितुमर्हति। प्रश्नः भवति कथम् असामर्थ्यं? तदा भाष्यकारः तदेव उत्तरं ददाति, सापेक्षम् असमर्थं भवति। अत्र असामर्थ्य इति विषये अत्र कैयटः कथयति इह यः प्रकृत्यर्थोपाधिः प्रत्ययान्तेन अन्तर्भावयितुं शक्यः तदुपाधेरेव प्रत्ययेन भाव्यं न च गोमान् इत्येतत् प्रकृत्यर्थस्य आनन्तर्यं गमयितुं शक्नोति इति तदभिधानाय वाक्यमेव प्रयुज्यते। स्वस्वामिभावस्तु सत्यैव अन्तर्भावितः, अतः तत्प्रतीतिर्भवत्येव। फलतः अनन्तरादियुक्ते सति तत्र तेषां तत्र असामर्थ्यात् तत्र प्रत्ययस्य विधानं न भवितुमर्हति इति कैयटेनापि प्रतिपादितं, नागेशेनापि प्रतिपादितं, भाष्यकारस्तु प्रतिपादयत्येव। अग्रे तावत् पुनः विचारः भवति यथैव तर्हि क्रियमाणे अस्ति गृहे असामर्थ्यात् अनन्तरादिषु न भवति एवं अक्रियमाणेऽपि न भविष्यति। यथा अस्ति ग्रहणे असामर्थ्यात् अनन्तरादिषु प्रयोगे तत्र मतु प्रत्ययः न भवति, एवं अक्रियमाणेऽपि न भविष्यति।
अर्थात अक्रियमाणेपि तत्र प्रत्ययः न भवति। एतस्य किं तात्पर्यं? यतोहि अयं विषयः गूढः प्रतीयते। कैयटः एतस्य भाष्यग्रन्थस्य सम्यक्तया विवरणं कथयति। सः कथयति प्रकृत्यर्थविषयपदापेक्षं तृतीयत्वं गावः सन्ति अनन्तराः अस्य। तो प्रकृत्यर्थम अत्र प्रकृति अत्र गावः इति वर्तते। सन्ति अस्य इति अर्थः, सन्ति इत्यपि प्रकृति विशेषणम्, अस्य इति षष्ठ्यर्थः तत्र क्षम्यतां तत्र मतुवर्थः वर्तते। तद् भिन्नं पदं वर्तते अनन्तर इति। अतः प्रकृत्यर्थ विषय पदापेक्षं तृतीयत्वम्, अत्र अनन्तर इत्यस्य तृतीयत्वं वर्तते। तत्र अस्ति ग्रहणे क्रियमाणे केवले एव अस्त्यर्थः उपाधिभावेन प्रत्ययान्ते अंतर्भवति। असति तु अस्ति ग्रहणे धर्मान्तरावच्छिन्नस्यापि अस्त्यर्थस्य अंतर्भावः आशंक्येत इत्यर्थः। अर्थात असति तु अस्ति ग्रहणे यदा अस्ति ग्रहणं भवति तर्हि धर्मान्तरावच्छिन्नस्यापि अस्त्यर्थस्य अंतर्भावः, धर्मान्तरावच्छिन्नस्य अर्थात अन्य धर्मावच्छिन्नस्य अपि तत्र अस्त्यर्थस्य अत्र अंतर्भावः भवितुम् अर्हति। तत्र क्रियमाणे अस्ति ग्रहणे अस्थर्थस्यैव तत्र आन्तर्याभावावगमात् वाक्ये यत् तृतीयं पदम् अनन्तरः इति तद्वृत्तौ स्वार्थप्रतिपादनाय अवश्यं प्रयोक्तव्यं। तत्प्रयोगे च असामर्थ्यं वर्तते। अतः क्रियमाणे अस्ति ग्रहणे अनेकस्यापि उपाधेः अंतरसंभावनया वृत्तौ अनन्तरपदप्रयोगमन्तरेणापि आनन्तर्यावगमात् असामर्थ्यं न स्यात् इति कस्यचित् कथनं वर्तते। तद्विषये अत्र विवेचनं वर्तते। अयम् आक्षेपः वर्तते। यदा अत्र अस्थर्थः भवति तथैव प्रकृत्यर्थेन अन्तरादीनाम् अर्थानां ग्रहणं चेत् भवति तर्हि तत्रैव तस्य समाहारस्य सत्त्वात् तदर्थः प्रतीयेत। अत्र अनन्तरादिग्रहणाभावेपि तत्र तस्य अर्थस्य क्रोडीकरणात् अत्र कार्यं भवितुम् अर्हति इति आशयः। अत्र तत्र असामर्थ्यम् अपि न भवति इति भाष्यास्यम् अत्र प्रकटितवान् कैयटः। यः आक्षेप विषयकः वर्तते। भाष्यकारः एतस्य समाधानं क्रियते। भाष्य समाधानं विदधाति भाष्यकारः। अस्त्यत्र विशेषः। कः विशेषः वर्तते? सः कथयति क्रियमाणे अस्ति ग्रहणे न अंतरेण तृतीय पदस्य प्रयोगम् अनन्तरादि अर्थः गम्यन्ते। अर्थात् यदा अस्ति ग्रहणस्य प्रयोगः भवति यावत् अनन्तरादि पदानां प्रयोगः न भवति तावत् अनन्तरादयः अर्थः न प्रतीयन्ते। अक्रियमाणे पुनः अस्ति ग्रहणे अंतरेणापि तृतीयस्य पदस्य प्रयोगम् अनन्तरादयः अर्थः गम्यन्ते। यदा अत्र प्रयोगः भवति अत्र तथा अंतरेणापि अस्ति ग्रहणे पुनः अस्ति ग्रहणे अंतरेणापि तृतीयस्य पदस्य प्रयोगम् अनन्तरादयः अर्थाः गम्यन्ते। तत्र एवं क्षम्यताम् अक्रियमाणे पुनः अस्ति ग्रहणे यदा तत्र अस्ति ग्रहणं न क्रियते तदा तृतीयस्य पदस्य अनन्तरादीनां तत्र प्रयोगस्य विनापि अत्र अनन्तरादः अर्थाः गम्यन्ते इति कथनं वर्तते तेषां तत्र तया रीत्या। तदा प्रश्नः भवति इह कस्मान् न भवति चित्रगुः शबलगुः। चित्राः गावः समीपे सन्ति अस्य, शबलाः गावः सन्ति समीपे अस्य, अत्र कथं न भवति? कथमिति बहुव्रीहिणा उक्तत्वान् मत्वर्थस्य। अत्र मत्वर्थः बहुव्रीहिणा कथिता भवति। अतः चित्रगु इत्यत्र शबलगु इत्यत्र मतु प्रत्ययः न भवति। उक्तार्थानाम् अप्रयोगः इति रीत्या। पुनः प्रश्नः भवति अथ हि कस्मान् न भवति चित्रा गावः यस्य सन्ति इति अत्र कथं न भवति? कुतः कस्मान् न भवति? प्रश्नः भवति। प्रश्नस्य उपरि प्रश्नः। पूर्वं प्रश्नः भवति चित्रा गावः यस्य सन्ति इति विग्रहः वर्तते। तो अत्र मतु प्रत्ययः कथं न भवति? एतस्य प्रश्नस्य उपरि प्रश्नः भवति कुतः कस्मान् न भवति?
अर्थात अवयवात् न भवति अथवा समुदायात् न भवति इति प्रश्नः सञ्जातः। तत्र तस्मिन् विषये भाष्यकारः पूर्वं पृच्छति अवयवात् कस्मात् न भवति, उत्तरमपि ददाति असामर्थ्यात् न भवति। कथम् असामर्थ्यं सापेक्षम् असमर्थं भवति, यतो हि यः अवयवः भवति स अवयविनम् आकाङ्क्षते, अतः तत्र यः साकाङ्क्षं भवति इति कृत्वा असमर्थं भवति, असमर्थत्वात् अत्र प्रत्ययः नास्ति। पुनः प्रश्नः भवति समुदायात् तर्हि कस्मात् न भवति, उच्यते समुदायः प्रातिपदिकसंज्ञकः नास्ति, प्रातिपदिकात् तद्धितोत्पत्तिरिति मते अयं तत्र समाधानविशेषः भवति अप्रातिपदिकत्वात्। ननु च भोः आकृतौ शास्त्राणि प्रवर्तन्ते, शास्त्राणि आकृतौ प्रवर्तन्ते अर्थात जातौ प्रवर्तन्ते। तद् यथा सुसुपेति वर्तमाने अन्यस्य चान्यस्य च समासः भवति, सुबन्त सुबन्तं सुबन्तेन सह समस्यते। तो अत्र सुप्त इति जातिः, तेन सुप्तो जात्या समेषामपि ग्रहणं भवति, किन्तु सुसुपेति वर्तमाने अन्यस्य च समासः भवति। उच्यते सत्यमेव तत्। आकृतिस्तु प्रत्येकं परिसमाप्यते। आकृति ही प्रत्येकम, आकृति नाम जाति, प्रत्येकम अर्थात प्रत्येकम शब्दे परिसमाप्यते अर्थात प्रत्येकम शब्दं भवति सम्यक्तया। तो यावत्तेतत् परिसमाप्यते ज्ञाप प्रातिपदिकात् इति तावतः उत्पत्त्या भवितव्यम्, अर्थात यस्मिन् ज्ञाप प्रातिपदिक इत्यत्र परिसमाप्यते सा सुप्तो जातिः, तस्मात् तत्र प्रत्ययः भवति। अवयव चैतत् परिसमाप्यते न समुदाय। तो ज्ञाप तो तत्र ज्ञन्तत्वम् आवन्तत्वम् प्रातिपदिकत्वम् अवयवे परिसमाप्यते, न तो समुदाय परिसमाप्यते इति। अवयवात् प्रत्योत्पत्तिर्भवति, समुदायात् प्रत्योत्पत्तिर्न भवति प्रातिपदिकत्वात् इति अत्र भाष्यकारः कथितवान्। एतद् विषये शोभनं विवेचनम् अत्र कैयटस्यापि वर्तते। कैयटः सापेक्षम् इति प्रतीकमादाय कथयति। चित्रा गावो अस्य सन्ति इत्यत्र चित्रा इति यत् पदं वर्तते तद् विशेषणवाचकं वर्तते। विशेषणवाचकत्वात् सह विशेष्यम् अपेक्षते। अतएव अत्र कैयटः कहते चित्रा इति गुणपदं विशेष्यापेक्षं द्रव्यद्वारेणैव चित्रार्थस्य देवदत्तादिना सम्बन्धात् गावः इत्येतदपि गुणापेक्षम् इत्येकार्थी भावं प्रतिपत्तुं न शक्नोति। तस्माद् वृत्तौ चित्रादि गुणान् अपेक्ष प्रकृत्यर्थः उपसर्जन प्रत्ययार्थावगमात् समानार्थमेव वाक्यं प्रदर्शयितव्यं गावः सन्ति अस्य इति रूपेण। अप्रातिपदिकत्वात् इति प्रतीकमादाय कैयटः कथयति यदा सुबन्तात् प्रत्ययोत्पत्तिः समर्थात् प्रत्ययः प्रातिपदिकत्वात् परः श्रूयते इत्येव आशयं, तदा सुबन्त समुदायस्य समासग्रहणात् नियमार्थत्वात् अप्रातिपदिकत्वं भवति। सुबन्तत्वमपि नास्ति, समुदायात् सुपः अविधानात्, यतो हि सुपः विधानं समुदायात् न भवति, प्रातिपदिकात् भवति। प्रातिपदिक समुदायस्यापि तत्र अर्थान्तरोपजनाभावात् एका प्रातिपदिक संज्ञा नास्ति इति अप्रातिपदिकत्वं तत्र वर्तते। विशेषण विशेष भाव से ही पदावस्थायां प्रादुर्भावः, अतः न तु प्रातिपदिकावस्थायाम्, अतः तत्रापि कार्यं न भवति। एवं रूपेण एतस्य सम्यक् विवेचनं कृतवान् कैयटः। अग्रे तावत् आकृतौ इति लिखितं वर्तते। आकृतिस्तु प्रत्येकं परिसमाप्यते। तो अत्र एतद् विषये अत्र विचारः प्रवर्तते। अत्र पुनः आकृतिस्तु प्रत्येकं परिसमाप्यते इति विषये अत्र ततः पूर्वं ननु च भो आकृतौ शास्त्राणि प्रवर्तन्ते इति यद् भाष्यं वर्तते, तत्र आकृतौ इति प्रतीकमादाय अत्र कैयटः कथयति जातौ कार्यमुच्यमानम् अपेक्षित व्यक्तिगत संख्या विशेषं सर्वतः प्रवर्तते। आकृतौ शास्त्राणि प्रवर्तन्ते इत्यस्य आशयं ब्रूते। अयं कैयटः जातौ कार्यम् उच्यमानम् अनपेक्षित व्यक्तिगत संख्या विशेषं सर्वतः प्रवर्तते। अनपेक्षित व्यक्तिगत संख्या विशेषं सर्वतः प्रवर्तते
यथा ब्राह्मणो न हन्तव्यः। अत्र ब्राह्मण इत्यत्र अनपेक्षित व्यक्तिगत संख्या विशेषम अत्र प्रवर्तते। तेन ब्राह्मणो न हन्तव्य इत्यनेन ब्राह्मण जात्यवच्छिन्न न हन्तव्य इत्यर्थः भवति तस्य। ततस्य प्रातिपदिक समुदायस्यापि प्रत्योत्पत्तिः प्रसंगः स्यात्। अग्रे तावत् यत् भाष्यकारः कथयति यत् आकृतिस्तु प्रत्येकं परिसमाप्यते। एतद् विषये अत्र भाष्यकारः कथयति आश्रयगत एकत्व संख्या विशिष्टा जातिः कार्ये आश्रियते यथा पशुना यजेति इति भावः। ज्ञाप प्रातिपदिकात्यत्र एकवचनान्तानां समाहार निर्देशात् गुणे संख्यायाः विवक्षितत्वात् एकैकस्मात् प्रातिपदिकात् प्रत्योत्पत्तिः न तु समुदायात् इत्यर्थः इति भाष्याशं कैयटः आह। तो एवं रूपेण एतेषां शोभनं व्याख्यानं वर्तते। अग्रे भाष्यकारः पुनः वदति अतिः कस्मान्न भवति, अर्थात् पंच गावः सन्ति अस्य पंचगुः दशगुः। पंच गावः सन्ति अस्य दश गावः सन्ति अस्य इति एवं भूतः कश्चन विग्रहः वर्तते। तो अत्र मतु प्रत्ययः कथं न भवति। उच्यते प्रत्येकम् असामर्थ्यात्, अर्थात पंच इति यत् पंच गावः सन्ति अस्य इति विग्रहे पंच शब्दोपि तत्र असमर्थः वर्तते, गावः इति शब्दोपि असमर्थः वर्तते। पंच इति शब्दः संख्यावाचकत्वात् सांख्येयं तत्र गाम् अपेक्षते। एवमेव गो शब्दः संख्येयवाचित्वात् अत्र संख्यां समुपेक्षते इति कृत्वा अत्र प्रत्येकम् असामर्थ्यं भवति। समुदायात् यः समुदायः वर्तते सः अप्रातिपदिकः, समुदायस्य अप्रातिपदिकत्वात्, समुदायात् अप्रातिपदिकत्वात्। समासात् चेत् समासः उच्यते तर्हि समासेन सः अर्थः उच्यते बहुव्रीहि समासेन। अतः उक्तादन्यः प्रयोगः इति कृत्वा अत्र मतु प्रत्ययस्य प्रयोगः न स्यात्। एवं रूपेण अत्र काचन विप्रतिपत्तिः कथिता। भाष्यकारः एतद् विषये पुनः अपि वक्ति नैतत् सारम् उक्ते ही प्रत्यार्थे उत्पद्यते। उक्तेपि प्रत्यार्थे उत्पद्यते, अर्थात प्रत्यार्थस्य कथनेपि तत्र प्रत्ययः भवति। यथा द्विगु समाहारः द्विगु यत्र समासः वर्तते तत्रापि द्विगुसमस्तात् शब्दात् तद्धित प्रत्ययस्य उत्पत्तिः दृश्यते। यथा द्वैमातरः, अत्र द्वैमातरः द्वौ मातरौ यस्य सः इति विग्रहे अत्र यद्यपि द्वन्द्व समासः वर्तते तथापि अत्र अण् प्रत्ययः भवति। क्षम्यताम्, अत्र तत्र द्विगु प्रत्ययान्तादपि अत्र प्रत्ययः भवति, तेन द्वैमातुरः भवति, पञ्चनापीतिः इति भवति। एवं प्रयोगः अत्र एवं भूतः इति सिद्ध्यन्ति। भाष्यकारः अत्र कथयति अत्र द्विगु समासः अस्त्येव नहीं, अपि तु बहुव्रीहि समासः वर्तते। नैव द्विगुः कस्तर्हि बहुव्रीहिः। उच्यते अवादत्वात् द्विगुः प्राप्नोति, अवादत्वात् अत्र द्विगुः समासः स्यात्। उच्यते अंतरंगत्वात् बहुव्रीहि भविष्यति, अंतरंगत्वात् अत्र बहुव्रीहि समासः भवति। प्रश्नः भवति कथम अंतरंगत्वम् अत्र जायते। भाष्यकारः कथयति अन्य पदार्थे बहुव्रीहि वर्तते, विशिष्टे अन्य पदार्थे तद्धितार्थे द्विगुः, तस्मिंश्च अस्य तद्धिते अस्ति ग्रहणं क्रियते। अतः अत्र अन्य पदार्थे बहुव्रीहि वर्तते, विशिष्टे अन्य पदार्थे तद्धितार्थे द्विगुः वर्तते, तो तस्मिंश्च अस्य तद्धिते अस्ति ग्रहणं क्रियते, तद्धिते अस्ति ग्रहणम् अपि क्रियते। तो अस्माद्धेतोः अत्र अंतरंग कार्यं बहुव्रीहि कार्यं वर्तते, अंतरंगत्वात् बहुव्रीहि कार्यं भविष्यति इत्येव रूपेण समाहितवान्। अत्र
यद भाष्यकारस्य कथनं वर्तते तस्मिंश्चास्य तद्धिते अस्ति ग्रहणं क्रियते इति विषये नागेशः किंचित सम्यक्तया भाष्यग्रन्थं विवृणोति। सः कथयति अस्य द्विगो अर्थद्वारा निमित्तभूते तद्धिते इत्यर्थः एवञ्च पंचगुः इत्यादौ न द्विगुः किन्तु बहुव्रीहि समासः एव वर्तते। अतः ततः मतु प्रत्ययः न भवति। कथं न भवति? मध्वर्थस्य उक्तत्वात्। पुनः कथयति एषा सिद्धांत युक्तिर्नास्ति तावतापि अबाधत्वात् अबाधत्व अहानि अबाधत्व से हानि न भवति। अच सामान्यापेक्षयणः विशिष्ट सवर्णाजपेक्ष दीर्घेण बाध दर्शनात्। अच सामान्यापेक्षयणः विशिष्ट सवर्णाजपेक्ष दीर्घेण बाधा दृश्यते यतु सामान्यापेक्षं विशेषोपेक्षात् अंतरंगम इति भाष्य ग्रंथः वर्तते। यत्तेन यत् सूच्यते तत् उचितं नास्ति। कथम अधिकापेक्षत्वेन बहिरंगत्वस्य एतद् भाष्य तात्पर्यात् अतएव सुबंत सामान्यापेक्षः बहुव्रीहि तद् विशेषापेक्षः द्विगुः इति भाष्ये कथनं नास्ति। तस्मात् उक्तस्थले द्विगोः सावकाशत्वेन परत्वात् तत् बहुव्रीहिरेव इत्येवं तात्पर्यं नागेशः भाष्यकारस्य तात्पर्यं कथितवान्। अग्रे तावत् विचारः भवति यत् यदि तर्हि अतिप्रसंगाः सन्ति इति तद्धित विधौ अस्ति ग्रहणं क्रियते बहुव्रीहोऽपि अस्ति ग्रहणं कर्तव्यम्। अर्थात् अतिप्रसंगाः सन्ति इति कृत्वा मतु प्रत्यय विधान विषये गावः सन्ति अस्य एवं रूपेण सन्ति इत्यादि प्रयोगेण अर्थात् अस धातोः प्रयोगः क्रियते तद्धित विषये एवमेव बहुव्रीहि विषयेऽपि तादृशः अस्ति ग्रहणं करणीयम् अस्ति युक्तात् तत्र स्यात् अनन्तरादि युक्तात् तत्र बहुव्रीहि समासः न भवेत् एतदर्थम् अत्र अस्ति ग्रहणं करणीयम् इति प्रश्नः। अथ न सन्ति तद्धित विधौ अपि नार्थः अस्ति ग्रहणेन। अत्र समाधानं वदति अथ न सन्ति तद्धित विधौ अपि नार्थः अस्ति ग्रहणेन। अर्थात् तद्धित विधौ अपि अत्र अस्ति ग्रहणस्य आवश्यकता न वर्तते। न सन्ति तद्धित विधौ अपि अर्थात् नार्थः अस्ति ग्रहणे अर्थि ग्रहणस्य तत्र प्रयोजनः न वर्तते। अनविधानादेव अनिष्टाप्रसंगात् इति उच्यते। एतत् सर्वमपि विषयं मनसि निधाय भाष्यकारः एतत् समाधानं विदधाति। सः कथयति सत्यम् एवमेव एतत् क्रियते तु इदानीं तद्धित विधौ अस्ति ग्रहणं तद्धित अस्ति ग्रहणं क्रियते तद्वै क्रियमाणापि प्रत्ययविध्यर्थं तद्वै क्रियमाणमपि प्रत्ययविध्यर्थं वर्तते न उपाध्यर्थम्। अर्थात् प्रकृत्यर्थोपाधित्वेन तत्र अस्ति ग्रहणस्य आवश्यकता नास्ति अपितु अस्तिमान् इति प्रयोगस्य सिद्धये तत्र अस्ति ग्रहणम् आवश्यकं वर्तते। तेन अस्तिमान् इति रूपं भवति मतु प्रत्ययेन अस्ति अस्य इति अस्तिमान् एवं रूपेण प्रयोगः भवति। प्रश्नः भवति अत्र यथा सर्वेभ्यः प्रातिपदिकेभ्यः मतु प्रत्ययः अस्ति अस्य अस्ति अस्मिन् इत्यर्थे भवति तर्हि अस्ति शब्दात् कथं न प्रत्ययः स्यात्? यदर्थम् अस्ति इति पदस्य पृथक्तया ग्रहणं भवता क्रियते। उत्तरं वदति यत् अस्ति इति प्रातिपदिकं नास्ति अपि तु तिङन्तं पदं वर्तते। तिङन्तस्य पदस्य प्रातिपदिकसंज्ञा भवत्येव नहि। अतः ज्ञाप्रातिपदिकात् इत्यधिकारात् प्राप्तः यः प्रातिपदिक शब्दः तेन प्रातिपदिक शब्देन एतस्य अस्ति इति पदस्य ग्रहणमेव न स्यात् इति कृत्वा तत्र अस्तिमान् इति प्रयोगसिद्धे अस्ति ग्रहणं तत्र चरितार्थं भवति इति भाष्यकारः समाहितवान्। तत्र कश्चन कथयति नैष दोषः अव्ययम् एषः अस्ति शब्दः। एषः अस्ति शब्दः तिङन्तपदं नास्ति अपितु अव्ययपदं वर्तते। अत्र नैषः अस्तेर्लट् लकारस्य रूपं कथम् अव्ययत्वम्? एतस्य अव्ययसंज्ञा कथं भवति? उच्यते विभक्तिस्वरप्रीतिरूपकाश्च निपाताः भवन्ति।
विभक्ति स्वर प्रतिरूपकाश्च निपातः भवन्ति इति कथनं वर्तते। भवन्ति इति निपात संज्ञा निपातः अव्यम इति अव्यय संज्ञा विभक्ति स्वर प्रतिरूपकाश्च निपातः भवन्ति इति एतेषां निपात संज्ञा भवति। अस्ति प्रवृत्तीनाम् एवं भूतानां शब्दानां निपातः यः भवति तस्य अव्यय संज्ञा भवति। उच्यते एवमपि न सिद्ध्यति। किं कारणम्? अस्तिना सामानाधिकरणे मतु विधीयते। अस्तिना सामानाधिकरणे गावः सन्ति अस्य एवं रूपेण अस्तिना समानाधिकरणे मतु विधीयते। अत्र अस्ति अस्ति अस्य एवं रूपः कश्चन विग्रहः न भवितुमर्हति। नहि च अस्तेः अस्तिना सामानाधिकरणं भवितुमर्हति। अतः अत्र न भवितुमर्हेत् प्रत्ययः इति कस्यचित् जिज्ञासा। एतद् विषये भाष्यकारः कथयति तदेतत् क्रियमाणमपि प्रत्ययविध्यर्थं नो क्रियमाणमपि प्रत्ययविध्यर्थं नोपाध्यर्थम्। अर्थात् क्रियमाणं यत् अस्ति ग्रहणम् अत्र वर्तते प्रत्ययविध्यर्थं वर्तते प्रकृत्यर्थोपाधित्यर्थं न वर्तते। तस्मात् द्विगो तद्धितस्य प्रतिषेधः वक्तव्यः। तस्मात् द्विगो समस्ता शब्दात् तद्धितस्य प्रतिषेधः कथनीयः। यदि तन्नास्ति सर्वत्र मत्वर्थे प्रतिषेधः एवं कथनीयमस्ति सति हि तस्मिन् न एतत्सिद्धम् अर्थात् तत्र दोषः न भवति एवं रूपेण प्रतिपादितवान्। अग्रे तावत् भाष्यकारः एतद् विषये कथयति अथ मत्वर्थीयात् मत्वर्थीयेन भवितव्यम्। अर्थात् कश्चन एवं भूतः शब्दः वर्तते यस्मात् मतवर्थे प्रत्ययः जातः। तस्मादेव शब्दात् पुनः मत्वर्थे प्रत्ययः भवितुम् अर्हति न वा इति प्रश्नः। यथा अत्र दण्डः अस्ति अस्य इति दण्डी दण्डी अस्ति यस्मिन् गृहे तद्गृहं दण्डिमत् गृह्यम् अत्र दण्डिमत् इति प्रयोगः भवितुम् अर्हति न वा इति प्रश्नः। अतएव तं प्रश्नमादाय अत्र भाष्यकारः कथयति अथ मत्वर्थीयान् मत्वर्थीयेन भवितव्यम्। अर्थात् मतुवर्थ प्रत्ययान्तात् शब्दात् मतुवर्थः प्रत्ययः करणीयः इति प्रश्नः। अर्थात् करणीयो वा न वा करणीयः। भाष्यकारः कथयति न भवितव्यम् तत्र न भवितुमर्हति। किं कारणम्? अर्थगत्यर्थः शब्दप्रयोगः। अर्थगत्यर्थः अर्थप्राप्त्यर्थः इत्यर्थः। यतोहि तत्र गतिशब्दः प्राप्त्यर्थकोऽपि वर्तते। अतः अर्थगत्यर्थः अर्थप्राप्त्यर्थः शब्दप्रयोगः वर्तते। अर्थं सम्प्रत्याय प्रत्याययिष्यामि अर्थात् अनेन शब्देन इमम् अर्थं सम्प्रत्याययिष्यामि एतदर्थं तत्र शब्दः प्रयोगः भवति। तत्र एकेन शब्देन तस्य अर्थस्य उक्तत्वात् तस्यैव अर्थस्य पुनः कथनाय द्वितीयस्य शब्दस्य प्रयोगः न भवति इति भाष्यकारस्य आशयः। अतएव भाष्यकारः कथयति तत्र एकेन उक्तत्वात् तस्य अर्थस्य द्वितीयस्य प्रयोगेण न भवितव्यम् अर्थात् तस्यैव अर्थस्य बोधनाय कश्चन अपरोऽपि शब्दः न प्रयुक्ते। किं कारणेन न प्रयुज्यते? उक्तार्थानाम् अप्रयोगः यः अर्थः पूर्वमेव केनापि शब्देन कथितः वर्तते तस्यैव अर्थस्य बोधनाय कश्चन अपरोऽपि शब्दः तत्रैव न प्रयुज्यते इत्यर्थः इत्तात्पर्यं वर्तते। अतएव एतस्य विषये अत्र उच्यते यस्य यवमान अस्ति तस्य यवैरपि तत्सम्बन्धद्वारेण सम्बन्धः अस्ति यवमान इत्यनेनैव यवमत् सम्बन्धागमात् इति एवं रूपेण कैयटः प्रतिपादयति। अग्रे तावत् पुनः आक्षेपः भवति न तर्हि इदानीम् इदं भवति दण्डिमती शाला हस्तिमती उपत्यका यथा पूर्वस्माभिः उक्तम्। दण्डः अस्ति अस असौ दण्डी दण्डिनः सन्ति अस्यां शालायां सा शाला दण्डिमती शाला भवति तर्हि दण्डिमती इति प्रयोगः कथं स्यात् इति एवमेव हस्तिमती उपत्यका हस्तः अस्ति अस्य या हस्ताः सन्ति अस्य इति हस्तिनः हस्तिना
हस्तिनः सन्ति अस्याम इति हस्तिमतीशाला। तो हस्तिमतीशाला इत्यत्र दण्डमती इति शाला इत्यत्र एव भूतः प्रयोगः कथं भवितुमर्हति? अस्य समाधानं भाष्यकारः कथयति। भवति अयं भूतः प्रयोगः अर्थान्तरे वृत्तात् अर्थान्तरे वृत्तिः, अर्थात पूर्वम अत्र षष्ठ्यर्थे प्रत्ययः, अर्थात दण्डः अस्ति अस्य इति विग्रहे षष्ठ्यर्थे अत्र मतु प्रत्ययः भवति। तेन दण्ड शब्दात् अति इनिठनौ सूत्रेण इन प्रत्यय कृते सति दण्डिनः बहुत्वविवक्षायां दण्डिनः इति एवं भूतः प्रयोगः भवति। पुनः सप्तम्यर्थे तत्र मतु प्रत्ययः भवितुमर्हति। दण्डिनः सन्ति अस्मिन् अस्यां क्षमतां दण्डिनः सन्ति अस्यां शालायां, तत्र अस्मिन् इत्यर्थे पुनः मतु प्रत्ययः भवितुमर्हति। अतएव भाष्यकारः कथयति षष्ठ्यर्थे वा वृत्तं सप्तम्यर्थे वर्तते, सामर्थ्ये सप्तम्यर्थे वा वृत्तं षष्ठ्यर्थे वर्तते। अर्थात पूर्वं षष्ठ्यर्थे प्रत्ययः संजातः मतु प्रत्ययः, तर्हि तस्मादेव मतुबन्तात् सप्तम्यर्थे प्रत्ययः भवितुमर्हति। तस्य अकथितत्वात् एवमेव यदा पूर्वं सप्तम्यर्थे मतु प्रत्ययः संजातः अनन्तरं षष्ठ्यर्थे प्रत्ययः क्वचित् आवश्यकः भवति, तर्हि तत्र प्रत्ययः मतुवर्थकः प्रत्ययः मतुबन्तादपि मतुवार्थकः प्रत्ययः कर्तुं शक्यते इति एतस्य तात्पर्यं वर्तते। अतः अतएव भाष्यकारः कथयति भवति अर्थान्तरे वृत्तान्तरे वृत्तिः षष्ठ्यर्थे वा वृत्तं सप्तम्यर्थे वर्तते, सप्तम्यर्थे वा वृत्तं षष्ठ्यर्थे वर्तते। एवं एतस्य समाधानं कथितवान् भाष्यकारः। अत्र कैयटः अपि तं विषयम् अत्र विवृणोति। एक जातीय ही संबंधे मतु न भवति, अर्थात एक अर्थक यस्मिन् अर्थे मतु प्रत्ययः संजातः तस्मिन् अर्थे मधुबन्तात् मतु प्रत्ययः या मतुवर्थकः प्रत्ययः न भवति, किन्तु तत्र भिन्न अर्थे भवितुमर्हति। यस्य हि यवमान् विद्यते तस्य यवा अपि सन्ति, इह तु यस्यां शालायां हस्तिनः गोमन्तश्च तस्यां न अवश्यं हस्ताः गावश्च सन्ति। छिन्नहस्तानामपि हस्तित्व जाति संबंधात् तद्देशा सन्निहित गोरपि गोमत्वाच्च। तो एवं भूतः एतस्य विचारः अत्र अद्य अस्माभिः कृतः वर्तते। अग्रेपि अत्र भूयान् विचारः समयाभावात् अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।